भो मित्राणि नमस्कारः। एकादशकक्ष्यायाः ऋतिका संस्कृतपुस्तकस्य पञ्चमपाठस्य अनुशिक्षणे भवतां स्वागतम्। मित्राणि, अद्य वयं पञ्चमपाठस्य द्वितीयभागं पठामः। पूर्वभागे अस्माभिः पठितं यत् हे प्रभो, सर्वेषां जनानां हृदयं मङ्गलभावयुक्तं चैतन्ययुक्तं सन्देहरहितं च कुरु इति। अग्रिमा पङ्क्तिः अस्ति, आन्तरं मम विकसितं कुरु आन्तरतर हे। अन्वयं कुर्मः। हे आन्तरतर मम आन्तरं विकसितं कुरु। इदानीं शब्दार्थान् भावं च अवगच्छामः। हे आन्तरतर इति पदम् आन्तरतर इति अकारान्तविशेषणवाचकपुंलिङ्गे सम्बोधने एकवचने च अस्ति। अर्थात् हे ईश्वर अथवा सृष्टिकर्ता इति भावः। आन्तरम् इति पदम् आन्तर इति अकारान्तविशेषणवाचकनपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति। अर्थात् हृदयम् इति। मम इति पदम् अस्मद् दकारान्तसर्वनामशब्दे षष्ठी विभक्तौ एकवचने च अस्ति। अर्थात् अस्माकम् इति भावः। विकसितम् इति पदम् वि उपसर्गः कस् धातुः क्त प्रत्ययः अर्थात् प्रफुल्लम् अथवा विशालम् इति। कुरु इति पदम् कृ उभयपदी धातुः लोट्लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति। अर्थात् करोतु इति भावः। भावार्थः अस्ति, हे सृष्टिकर्ता मम अथवा सर्वेषां जनानां हृदयम् आनन्दितं कुरु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। कुरु अर्थात् कुर्यात्। कः कुर्यात्? ईश्वरः कुर्यात्। आन्तरम् इत्यनेन कः भावः अस्ति? आन्तरम् इत्यनेन चित्तम् अथवा हृदयम् इति भावः अस्ति। ईश्वरः आन्तरम् अर्थात् हृदयं कीदृशं कुर्यात्? ईश्वरः आन्तरम् अर्थात् हृदयं विशालं कुर्यात्। ईश्वरः केषां हृदयं विशालं कुर्यात्? ईश्वरः अस्माकम् अथवा सर्वेषां हृदयं विशालं कुर्यात्। मम इति सर्वनामपदं कस्य अथवा केषां कृते प्रयुक्तम्? मम इति सर्वनामपदं कवेः अथवा अस्माकम् अथवा सर्वेषां कृते प्रयुक्तम्। कविः कं सम्बोधयति? कविः आन्तरतरम् अर्थात् ईश्वरं सम्बोधयति। अग्रिमा पङ्क्तिः अस्ति, योजय मां निखिलसङ्गे मुञ्च हे मम बन्धनम्। अन्वयं पश्यामः। हे ईश्वर, मां निखिलसङ्गे योजय मम बन्धनं मुञ्च। इदानीं शब्दार्थान् भावं च अवगच्छामः। योजय इति पदं युज् धातुः लोट्लकारस्य मध्यमपुरुषस्य एकवचनान्तरूपं विद्यते। अर्थात् नियोजितं कुरु इति भावः। माम् इति पदम् अस्मद् द्वितीया विभक्तौ एकवचने च अस्ति। अर्थात् कविम् अथवा आत्मानम् अथवा सर्वम् इति भावः। निखिलसङ्गे इति निखिलसङ्ग अकारान्त पुंलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अर्थात् सर्वेषां सङ्गे इति। मुञ्च इति पदं मुञ्च धातोः लोट्लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति। अर्थात् मुक्तिं देहि इति। बन्धनम् इति पदं बन्धन अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। अर्थात् सांसारिकदुःखबन्धनम् इति भावः। भावार्थं पश्यन्तु। हे प्रभो, माम् अर्थात् सर्वान् जनान् निखिलब्रह्माण्डैः अस्मिन् संसारे सर्वैः सह नियोजितं कुरु, तथा च स्वार्थभावेभ्यः सर्वेभ्यः मुक्तिं ददातु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। योजय कः योजयितुम् इच्छति? कविः योजयितुम् इच्छति।
माम् इति सर्वनामपदं कस्य कृते प्रयुक्तं? माम् इति सर्वनामपदं कवेः अथवा सर्वस्य कृते प्रयुक्तं। कविः आत्मानम् अथवा सर्वान् जनान् कुत्र योजयितुम् इच्छति? कविः आत्मानम् अथवा सर्वान् जनान् निखिलसङ्घे योजयितुम् इच्छति। निखिलसङ्घे इत्यनेन कः आशयः अस्ति? निखिलसङ्घे इत्यनेन सर्वेषां सङ्घे इति आशयः अस्ति। निखिलसङ्घे अत्र कः समासः अस्ति? निखिलसङ्घे इत्यत्र षष्ठी तत्पुरुषसमासः अस्ति। मुञ्च अर्थात् मुक्तिं देहि। कः मुक्तिम् इच्छति? कविः मुक्तिम् इच्छति। बन्धनम् इत्यनेन कः अभिप्रायः अस्ति? बन्धनम् इत्यनेन सांसारिकदुःखबन्धनम् इति अभिप्रायः अस्ति। कविः कुतः मुक्तिम् इच्छति? कविः सांसारिकदुःखबन्धनात् मुक्तिम् इच्छति। कविः सांसारिकदुःखबन्धनात् कस्य अथवा केषां मुक्तिम् इच्छति? कविः सांसारिकदुःखबन्धनात् स्वस्य अथवा सर्वेषां जनानां मुक्तिम् इच्छति। अग्रिमा पङ्क्तिः अस्ति सञ्चारय सकलकर्मसु शान्तं तव छन्दः। अन्वयं कुर्मः। सकलकर्मसु सञ्चारय शान्तं तव छन्दः। इदानीं शब्दार्थान् भावं च अवगच्छामः। सञ्चारय इति पदं सम् उपसर्गः चर् धातुः णिच् प्रत्ययः लोट् लकारस्य मध्यमपुरुषस्य एकवचनान्तरूपं विद्यते, अर्थात् योजय इति भावः। सकलकर्मसु इति पदं सकलकर्मन् इति नकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः बहुवचनम् अस्ति, अर्थात् सम्पूर्णकार्येषु इति भावः। शान्तम् इति पदं शम् धातुः क्त प्रत्ययः शान्त इति अकारान्तविशेषणवाचकनपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् सन्तुष्टम् इति भावः। छन्दः इति पदं छन्दस् इति सकारान्तनपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् भजनम् इति। भावार्थः अस्ति हे प्रभो माम् अर्थात् सर्वान् जनान् सम्पूर्णकार्येषु नियोजितं कुरु, अपि च भवतः भजनं शान्तिप्रदायकम् अस्ति। अधुना प्रश्नोत्तरमाध्यमेन पाठस्य भावम् अवगच्छामः। सञ्चारय कविः आत्मानम् अथवा सर्वान् जनान् कुत्र नियोजयितुम् इच्छति? कविः आत्मानम् अथवा सर्वान् जनान् सकलकर्मसु नियोजयितुम् इच्छति। सकलकर्मसु इत्यनेन कः भावः अस्ति? सकलकर्मसु इत्यनेन सम्पूर्णकार्येषु इति भावः अस्ति। सकलकर्मसु इत्यत्र कः समासः अस्ति? सकलकर्मसु इत्यत्र कर्मधारय समासः अस्ति। विग्रहवाक्यम् अस्ति सकलेषु कर्मसु इति। ईश्वरस्य भजनम् अर्थात् छन्दः कीदृशम् अस्ति? ईश्वरस्य भजनम् अर्थात् छन्दः शान्तम् अस्ति। शान्तम् इत्यनेन कः अभिप्रायः अस्ति? शान्तम् इत्यनेन शान्तिप्रदायकम् इति अभिप्रायः अस्ति। शान्तिप्राप्त्यर्थं किं करणीयम्? शान्तिप्राप्त्यर्थम् ईश्वरस्य गानं करणीयम्। अग्रिमा पङ्क्तिः अस्ति चरणपद्मे चित्तं मम निष्पन्दितं कुरु हे। अन्वयः अस्ति हे ईश्वर मम चित्तं चरणपद्मे निष्पन्दितं कुरु। इदानीं शब्दार्थान् भावं च अवगच्छामः। चरणपद्मे इत्यत्र चरणपद्म इति अकारान्त पुंलिङ्गे सप्तमी विभक्तौ एकवचने च अस्ति, अर्थात् कमलसदृश ईश्वरचरणयोः इति भावः। चित्तम् इति पदं चित्त अकारान्तनपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् हृदयम् इत्यर्थः। निष्पन्दितम् इति नि उपसर्गः स्पन्द् धातुः क्त प्रत्ययः निष्पन्दित इति अकारान्तनपुंसकलिङ्गे
द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् संलग्नं स्थिरम् इति। भावार्थः अस्ति, हे भगवन्, अस्माकं सर्वेषां जनानां हृदयं स्वकीयचरणयोः स्थापितं कुरु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन पाठस्य भावम् अवगच्छामः। निवेदयति अर्थात् निवेदनं करोति। कः स्थिरं कर्तुं निवेदयति? कविः स्थिरं कर्तुं निवेदयति। कविः किं स्थिरं कर्तुं निवेदयति? कविः चित्तं स्थिरं कर्तुं निवेदयति। वाक्ये मम इति सर्वनामपदं कस्मै अथवा केभ्यः प्रयुक्तम्? वाक्ये मम इति सर्वनामपदं कवये अथवा सर्वेभ्यः प्रयुक्तम्। कविः कस्य अथवा केषां चित्तं स्थिरं कर्तुं निवेदयति? कविः स्वस्य अथवा अस्माकं सर्वेषां जनानां चित्तं स्थिरं कर्तुं निवेदयति। कविः कम् अस्माकं सर्वेषां जनानां चित्तं स्थिरं कर्तुं निवेदयति? कविः ईश्वरम् अस्माकं सर्वेषां जनानां चित्तं स्थिरं कर्तुं निवेदयति। कविः ईश्वरम् अस्माकं सर्वेषां जनानां चित्तं कुत्र स्थिरं कर्तुं निवेदयति? कविः ईश्वरम् अस्माकं सर्वेषां जनानां चित्तं चरणपद्मे स्थिरं कर्तुं निवेदयति। चरणपद्मे इत्यनेन कः भावः अस्ति? चरणपद्मे इत्यनेन कमलसदृश ईश्वरचरणयोः इति भावः अस्ति। चरणपद्मे इत्यत्र समासः विग्रहश्च कः अस्ति? चरणपद्मे इत्यत्र कर्मधारयसमासः चरणौ पद्मे इव इति विग्रहः अस्ति। अग्रिमा पङ्क्तिः अस्ति, कुरु नन्दितम् अतिनन्दितम् अभिनन्दितं हे। अन्वयं पश्यामः। हे ईश्वर, नन्दितम् अतिनन्दितम् अभिनन्दितं कुरु। इदानीं शब्दार्थान् भावं च अवगच्छामः। नन्दितम् इत्यत्र नन्द धातुः क्त प्रत्ययः नन्दित इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् प्रसन्नं हृष्टम् इति। अतिनन्दितम् इत्यत्र अति उपसर्गः नन्द धातुः क्त प्रत्ययः अतिनन्दित अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् अतिप्रसन्नम् इति। अभिनन्दितम् इत्यत्र अभि उपसर्गः नन्द धातुः क्त प्रत्ययः अभिनन्दित इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् अभिप्रसन्नं हृष्टम् इति। भावार्थः अस्ति, हे ईश्वर, मम अर्थात् सर्वेषां जनानां चित्तं प्रसन्नम् अतिप्रसन्नं हृष्टं च कुरु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन पाठस्य भावम् अवगच्छामः। मनः कीदृशं कर्तव्यम्? मनः नन्दितम् अतिनन्दितम् अभिनन्दितं च कर्तव्यम्। नन्दितम् इत्यनेन कः अभिप्रायः अस्ति? नन्दितम् इत्यनेन प्रसन्नम् अथवा हृष्टम् इति अभिप्रायः अस्ति। अतिनन्दितम् इत्यनेन कः भावः अस्ति? अतिनन्दितम् इत्यनेन अधिकं प्रसन्नम् इति भावः अस्ति। केन मनः नन्दितम् अतिनन्दितम् अभिनन्दितं कर्तव्यम्? ईश्वरेण मनः नन्दितम् अतिनन्दितम् अभिनन्दितं कर्तव्यम्। कविः मनः अभिनन्दितार्थं किं करोति? कविः मनः अभिनन्दितार्थं भजनं करोति। कविः मनः अभिनन्दितार्थं कस्य भजनं करोति? कविः मनः अभिनन्दितार्थं ईश्वरस्य भजनं करोति। अग्रिमा पङ्क्तिः अस्ति, आन्तरं मम विकसितं कुरु आन्तरतर हे। अन्वयं कुर्मः। हे आन्तरतर, मम आन्तरं विकसितं कुरु। हे आन्तरतर
इति पदम् आन्तरतर इति अकारान्तविशेषणवाचकपुंलिङ्गे सम्बोधने एकवचने च अस्ति। अर्थात् हे ईश्वर इति भावः। आन्तरम् इति पदम् आन्तर इति अकारान्तविशेषणवाचक नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति। अर्थात् हृदयम् इति। मम इति पदम् अस्मद् इति दकारान्त सर्वनाम शब्दे षष्ठी विभक्तौ एकवचने च अस्ति। विकसितम् इति पदम् वि उपसर्गः कस् धातुः क्त प्रत्ययः अर्थात् प्रफुल्लम् अथवा विशालम् इति। कुरु इति पदम् कृ उभयपदी धातुः लोट् लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति। अर्थात् विधेहि अथवा कुर्याः इति। भावार्थः अस्ति हे भगवन् मम अर्थात् अस्माकं सर्वेषां जनानां हृदयम् आनन्दितम् अथवा विशालं कुरु इति भावः। अधुना प्रश्नोत्तरमाध्यमेन पाठस्य भावम् अवगच्छामः। आन्तरम् अर्थात् हृदयम् अथवा मनः। ईश्वरः मनः कीदृशं कुर्यात्? ईश्वरः मनः विकसितं कुर्यात्। विकसितम् इत्यनेन कः अभिप्रायः अस्ति? विकसितम् इत्यनेन प्रफुल्लम् इति अभिप्रायः अस्ति। वाक्ये मम इति सर्वनामपदं कस्य अथवा केषां कृते प्रयुक्तम्? वाक्ये मम इति सर्वनामपदं कवेः अथवा सर्वेषां जनानां कृते प्रयुक्तम्। ईश्वरः कस्य अथवा केषां मनः विकसितं कुर्यात्? ईश्वरः कवेः अथवा अस्माकं सर्वेषां जनानां मनः विकसितं कुर्यात्। कविः कं सम्बोधयति? कविः आन्तरतरं सम्बोधयति। आन्तरतर इति सम्बोधनपदेन कः अभिप्रायः अस्ति? आन्तरतर इति सम्बोधनपदेन हे ईश्वर इति अभिप्रायः अस्ति। एतावता अस्माभिः ऋतिका प्रथमः भागः इति संस्कृतपाठ्यपुस्तकस्य पञ्चमः पाठः पठितः। अग्रिमे पाठे पुनर्मिलामः। धन्यवादः।